वाल्मीकिरामायणं बालकाण्ड अथ 3सप्ततितमः सर्गः। यस्मिंस्तु दिवसे राजा चक्रे गोदानमुत्तमं तस्मिंस्तु दिवसे सूरो युधाजित्समुपेयिवान् पुत्रः केकयराजस्य साक्षात् भरतमातुलः। दृष्ट्वा पृष्ट्वा च कुशलं राजानमिदमब्रवीत्। केकयाधिपती राजा स्नेहात् कुशलमब्रवीत्। येषां कुशलकामोऽसि तेषां सम्प्रत्यनामयं स्वश्रियं मम राजेन्द्र द्रष्टुकामो महीपतिः। तदर्थमुपयातोह अयोध्यां रघुनन्दना। श्रुत्वा त्वहमयोध्यायां विवाहार्थं तवात्मजान् मिथिलामुपयातांस्तु त्वया सह महीपते। त्वरयाभ्युपयातोऽहं द्रष्टुकामः स्वसुसुतम्। अथ राजा दशरथः प्रियातिथिमुपस्थितं दृष्ट्वा परमसत्कारैः पूजार्हं समपूजयत्। ततस्तामुषितो रात्रिं सह पुत्रैर्महात्मभिः। प्रभाते पुनरुत्थाय कृत्वा कर्माणि कर्मवेत्। ऋषींस्तदा पुरस्कृत्य यज्ञवाटमुपागमत्। युक्ते मुहूर्ते विजये सर्वाभरणभूषितैः भ्रातृभिः सहितो रामः कृतकौतुकमङ्गलः। वसिष्ठं पुरतः कृत्वा महर्षीनपरानपि पितुः समीपमाश्रित्य तस्थौ भ्रातृभिरावृतः। वसिष्ठो भगवानेत्य वैदेहमिदमब्रवीत्। राजा दशरथो राजन् कृतकौतुकमङ्गलैः पुत्रैर्नरवरश्रेष्ठ धातारमभिकाङ्क्षते। दातृप्रतिगृहीतृभ्यां सर्वार्थाः प्रभवन्ति हि। स्वधर्मं प्रतिपद्यस्व कृत्वा वैवाह्यमुत्तमम्। इत्युक्तः परमोदारो वसिष्ठेन महात्मना। प्रत्युवाच महातेजा वाक्यं परमधर्मवेत्। कस्थितः प्रतिहारो मे कस्याज्ञा सम्प्रतीक्ष्यते। स्वगृहे को विचारोऽस्ति यथा राज्यमिदं तव। कृतकौतुकसर्वस्वा वेदिमूलमुपागताः मम कन्या मुनिश्रेष्ठा दीप्ता वह्नेरिवार्चिषः। सज्जोऽहं त्वत्प्रतीक्षोऽस्मि वेद्यामस्यां प्रतिष्ठितः। अविघ्नं कुरुतां राजा किमर्थमवलम्बते। तद्वाक्यं जनकेनोक्तं श्रुत्वा दशरथस्तदा प्रवेशयामास सुतान् सर्वान् ऋषिगणानपि। ततो राजा विदेहानां वसिष्ठमिदमब्रवीत्। कारयस्व ऋषिः सर्व ऋषिभिः सह धार्मिका। रामस्य लोकरामस्य क्रियां वैवाहिकीं विभो। तथेत्युक्त्वा तु जनकं वसिष्ठो भगवान् ऋषिः विश्वामित्रं पुरस्कृत्य सतानन्दं च धार्मिकं। प्रपामध्ये तु विधिवद्वेदिं कृत्वा महातपाः अलं चकार तां वेदिं गन्धपुष्पैः समं। ततः सुवर्णपालिकाभिश्च
चित्रकुम्भैश्च साङ्कुरैः अङ्कुराढ्यैः सरावैश्च धूपपात्रैः सदूपकैः शङ्खपात्रैः स्रुवैस्तृग्भिः पात्रैरर्घ्याभिपूरितैः लाजपूर्णैश्च पात्रीभिः रक्षतैरभिसंस्कृतैः दर्भैः समैः समास्तीर्य भिदवन्मन्त्रपूर्वकम् अग्निमादाय वेद्यां तु विधिमन्त्रपुरस्कृतं जुहावाग्नौ महातेजा वसिष्ठो भगवान् ऋषिः ततः सीतां समानीय सर्वाभरणभूषितां समक्षमग्नेः संस्थाप्य राघवाभिमुखे तदा अब्रवीज्जनको राजा कौसल्यानन्दवर्धनम् इयं सीता मम सुता सहधर्मचरितवा प्रतीच्छ चैनां भद्रं ते पाणिं गृह्णीष्व पाणिना पतिव्रता महाभागा छायेवानुगता सदा इत्युक्त्वा प्राक्षिपद्राजा मन्त्रपूतं जलं तदा साधु साध्विति देवानां वदतां तदा देवदुन्दुभिर्निर्घोषः पुष्पवर्षो महानभूत् एवं दत्त्वा तदा सीतां मन्त्रोदकपुरस्कृताम् अब्रवीज्जनको राजा हर्षेणाभिपरिप्लुतः लक्ष्मणागच्छ भद्रं ते ऊर्मिळामुद्यतां मया प्रतीच्छ पाणिगृह्णीष्व मा भूत्कालस्य पर्ययः तमेवमुक्त्वा जनको भरतं चाभ्यभाषत गृहाण पाणिं माण्डव्याः पाणिना रघुनन्दना शत्रुघ्नं चापि धर्मात्मा अब्रवीज्जनकेश्वरः श्रुतकीर्त्या महाबाहो पाणिं गृह्णीष्व पाणिना सर्वे भवन्तः सौम्याश्च सर्वे सुचरितव्रताः पत्नीभिः सन्तु काकुत्सा मा भूत्कालस्य पर्ययः जनकस्य वचः श्रुत्वा पाणीन् पाणिभिरास्पृशन् चत्वारस्ते चतसृणां वसिष्ठस्य मते स्थिताः अग्निं प्रदक्षिणीकृत्य वेदिं राजानमेव च ऋषींश्चैव महात्मानः सभार्या रघुसत्तमाः यथोक्तेन तदा चक्रुर्विवाहं विधिपूर्वकं काकुत्स्थैश्च गृहीतेषु ललितेषु च पाणिषु पुष्पवृष्टिर्महत्यासीदन्तरिक्षात्सु भास्वरा दिव्यदुन्दुभिर्निर्घोषै गीतवादित्रनिस्वनैः ननृतुश्चाप्सरस्सङ्घा गन्धर्वाश्च जगुःकलं विवाहे रघुमुख्यानां तदद्भुतमदृश्यता ईदृशे वर्तमाने तु तुर्भ्योद्गुष्टनिनादिते त्रिरग्निं ते परिक्रम्य ऊहुर्भार्यां महौजसः अथोपकार्यां जग्मुस्ते सभार्या रघुनन्दनाः राजाप्यनुययौ पश्यन् सर्षिसङ्गः सबान्धवाः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे 3सप्ततितमः सर्गः।